श्रीमद्वाल्मीकिरामायणं युद्धकाण्डम् अष्टात्रिंशः सर्गः स कृत्वा सुवेलस्य मतिपारोहणं प्रति लक्ष्मणा अनुगतो रामः सुग्रीवमिदमब्रवीत् विभीषणं च धर्मज्ञम् अनुरक्तं विश निषाचरं मन्त्रज्ञं च विधिज्ञं च श्लक्ष्मया परया गिरा सुवेलं साधुशैलेन्द्रम् इमां स सा धातुशतैश्चितम् अद्यारोहामे सर्वे वत्सा निशा मं ला चालोकष्यामो जिलय तस्य तस् रक्षस लंका चालोकमो तस्य तर येन मे मरणातायता भारा येन धर्मो न विज्ञा न न तृप्त न कुलम तथा राक्षसा नीचया बुद्धिया ये न गर, तस्मिन् में वर्तते रोषः कीर्तिर्ते राक्षसाधमे यधानी नीच से वधम द्रक्षा रक्षसा एक कुछ पापं काल पाशवशम गीचे न पा नात्मापचारेण कुलं तेन विनश्यति एवं सम्मन्त्रयन्नेव सक्रोधि रावणं प्रति रामः सुवेलमासाद्य नि उपाहृत, उपारुहत् पृष्टतो लक्ष्मणश्शयनं वग वगच्छत् समाहितः सशरं चापमुद्यम्य सुमहा सुमहद्विक्रमे रतः नभन्वारोहत् सुग्रीवः सामात्यस विभीषणः नीलो मैन्दो द्विविध एव च गजोरा गवाक्षो गवयः शरभो गन्धमान् मादनः पनस कुसु कुसुदश्चैव कुमुदश्चैव पनस हरो रम्भश मू यूतपः जाम्बवाञ्छसुषेणश्च ऋषभश्च महामतिः दुर्मुकस्य महातेजस् तथा एते बलिष्कपिहि येते चान्ये च भवो वानराशी ग्रग गामिनः देवा युवेग प्रवनास्थम् गिरिमगिरिचारिनः अद्य अद्यारोहन्त शतश सुबेलम् सुबेलम् यत्र राघवः तेत्वदीर्घेन कालेन गिरिमारुह्य सर्वतः ददुरुष्हु सदृशु शिखरे तस् विषक्तामी वत्से पुरी शुभा प्रवर द्वार प्राकार वर शोभिता लंका राक्षसंपूर्ण दधृशुर्हरी

मग मगमत्सूर्य संध्य प्रतिरिता पूर्ण चंद्र प्रदीप्ता क्षमा समति वर्त तत रामो हरिवाहिनी विभीषणेन प्रतिनंद्य सत्ता स लक्ष्मूत पूत संयुक्त सुवेल पृष्ठे न्यवस्यता सुख इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये युद्धकाण्डे अष्टात्रिंशः सर्गः